श्री गणेशाय नमः। अथ श्री शनि कवचम् विनियोगः। ओम अस्य श्री शनैश्चर वज्रपंजर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे। ध्यानम् नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमोजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। अथ श्री राहु कवचम् ओम अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रामबीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुरजानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धितवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम् ओम अस्य श्री केतु कवच स्तोत्र महामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः
केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रशमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे। अथ श्री बगलामुखी कवचम्। श्रुत्वा च बगलापूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्री बगलामुखी देवता लम्बीजाम् ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परात्परपरा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगलादेव्यः कवचं मनमुखोदितं नैव देयं मुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्री शनि राहु केतु हनुमत् बगलादेव्यार्पणमस्तु। अथ श्री शनि
कवचम् विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे। ध्यानम् नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमोजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धितवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतु कवच स्तोत्र महामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे
सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ। नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः। नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः। अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते। स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे। अथ श्री बगलामुखी कवचम्। श्रुत्वा च बगलापूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः। श्री बगलामुखी देवता लम्बीजाम् ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगलादेव्यः कवचं मनमुखोदितं नैव देयं मुख्याय सर्वसिद्धिप्रदायकं। पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्री शनि राहु केतु हनुमत् बगलादेव्यार्पणमस्तु। अथ श्री शनि कवचम्। विनियोगः।
ॐ अस्य श्री शनैश्चर वज्रपञ्जरकवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे। ध्यानम् नीलांबरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमम् कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमोजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्र मंत्रस्य चंद्रमा ऋषिः अनुष्टुप् छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडा निवारणार्थे धन धान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धितवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतु कवच स्तोत्र महामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे
सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ। नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः। नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः। अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे। अथ श्री बगलामुखी कवचम्। श्रुत्वा च बगलापूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् श्री बगलामुखी देवता लम्बीजाम् ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा परात्परपरा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे। पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगलादेव्याः कवचं मनमुखोदितं नैव देयं मुख्याय सर्वसिद्धिप्रदायकं। पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्री शनि राहु केतु हनुमत् बगलादेव्यार्पणमस्तु। अथ श्री शनि कवचम् विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य
कश्यप ऋषिः अनुष्टुप् छन्दः श्रीशनैश्चर देवता श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगः ऋष्यादिन्यासः श्रीकश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशनैश्चर देवतायै नमः हृदि श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यानम् नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चर प्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमोजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेरयन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः अथ श्री राहु कवचम् ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रामबीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुरजानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धितवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात् अथ श्री केतु कवचम् ॐ अस्य श्री केतु कवच स्तोत्र महामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे
जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं। चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महासुरः। ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ। नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः। नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः। अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते। स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे। अथ श्री बगलामुखी कवचम्। श्रुत्वा च बगलापूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः। श्री बगलामुखी देवता लम्बीजाम् ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुतां चैव कलत्रं कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगलादेव्याः कवचं मनमुखोदितं नैव देयं मुख्याय सर्वसिद्धिप्रदायकं। पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्री शनि राहु केतु हनुमत् बगलादेव्यार्पणमस्तु। अथ श्री शनि कवचम् विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः। श्री शनैश्चर देवता
श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्रीकश्यपऋषये नमः शिरसि अनुष्टुप्छन्दसे नमः मुखे श्रीशनैश्चरदेवतायै नमः हृदि श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे। ध्यानम् नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमोजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप्छन्दः राम बीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिका सूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धितवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतुकवच स्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप्छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं
चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रशमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे। अथ श्री बगलामुखी कवचम्। श्रुत्वा च बगलापूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्री बगलामुखी देवता लम्बीजाम् ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परात्परपरा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगलादेव्यः कवचं मनमुखोदितं नैव देयं मुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्री शनि राहु केतु हनुमत् बगलादेव्यार्पणमस्तु। अथ श्री शनि कवचम् विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे
जपे विनियोगः ऋष्यादिन्यासः श्रीकश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशनैश्चर देवतायै नमः हृदि श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यानम् नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमोजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। अथ श्री राहु कवचम् ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रामबीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धितवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम् ॐ अस्य श्री केतु कवच स्तोत्र महामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कम्बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं
ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रशमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे। अथ श्री बगलामुखी कवचम्। श्रुत्वा च बगलापूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्री बगलामुखी देवता लम्बीजाम् ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परात्परपरा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगलादेव्यः कवचं मनमुखोदितं नैव देयं मुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्री शनि राहु केतु हनुमत् बगलादेव्यार्पणमस्तु। अथ श्री शनि कवचम् विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः
श्रीकश्यप ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्रीशनैश्चर देवतायै नमः हृदि श्रीशनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यानम् नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमोजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेरयन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। अथ श्री राहु कवचम् ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप् छन्दः रामबीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धि प्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुरजानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः राहोरिदं कवचमृद्धितवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम् ॐ अस्य श्री केतुकवच स्तोत्रमहामन्त्रस्य त्र्यम्बक ऋषिः अनुष्टुप् छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं
चित्रवर्णः शिरः पातु भालं धूम्रशमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद् विजयी भवेत्। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे। अथ श्री बगलामुखी कवचम्। श्रुत्वा च बगलापूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्री बगलामुखी देवता लम्बीजाम् ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परात्परपरा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगलादेव्यः कवचं मनमुखोदितं नैव देयं मुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्री शनि राहु केतु हनुमत् बगलादेव्यार्पणमस्तु। अथ श्री शनि कवचम् विनियोगः। ॐ अस्य श्री शनैश्चर वज्रपञ्जर कवचस्य कश्यप ऋषिः अनुष्टुप् छन्दः श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे जपे विनियोगः। ऋष्यादिन्यासः श्री कश्यप ऋषये नमः शिरसि
अनुष्टुप्छन्दसे नमः मुखे श्रीशनैश्चरदेवतायै नमः हृदि श्रीशनैश्चरप्रीत्यर्थे जपे विनियोगाय नमः सर्वाङ्गे ध्यानम् नीलाम्बरो नीलवपुः किरीटी गृध्रस्थितस्त्राशकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमोजानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री राहु कवचम्। ॐ अस्य श्री राहु कवच स्तोत्रमन्त्रस्य चन्द्रमा ऋषिः अनुष्टुप्छन्दः रामबीजं नमः शक्तिः स्वाहा कीलकं राहुकृत पीडानिवारणार्थे धनधान्य आयुरारोग्य आदि समृद्धिप्राप्त्यर्थे जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं संहिकेयं करालास्यं लोकानामभयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षः स्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धितवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। अथ श्री केतु कवचम्। ॐ अस्य श्री केतुकवच स्तोत्रमहामन्त्रस्य त्र्यम्बकऋषिः अनुष्टुप्छन्दः केतुर्देवता कं बीजं नमः शक्तिः केतुरिति कीलकं केतुकृतपीडानिवारणार्थे सर्वरोगनिवारणार्थे सर्वशत्रुविनाशनार्थे सर्वकार्यसिद्ध्यर्थे केतुप्रसादसिद्ध्यर्थे जपे विनियोगः। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः
पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महासुरः ऊरू पातु महाशीर्षो जानुनीमेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री हनुमत् स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाः कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मणदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे। अथ श्री बगलामुखी कवचम्। श्रुत्वा च बगलापूजां स्तोत्रं चापि महेश्वर इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषिः अनुष्टुप् छन्दः श्री बगलामुखी देवता लम्बीजाम् ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी परा ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी गदा हस्ता सदा पातु मुखं मे मोक्षदायिनी वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी उदरं नाभिदेशं च पातु नित्यं परात्परा परात्परपरा पातु मम गुह्यं सुरेश्वरी हस्तौ चैव तथा पातु पार्वती परिपातु मे विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा पातु पुत्रं सुतां चैव कलत्रं कालिका मम पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा सन्देहि बगलादेव्यः कवचं मनमुखोदितं नैव देयं मुख्याय सर्वसिद्धिप्रदायकं पठनाद्धारणादस्य पूजनाद्वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः तस्य सर्वार्थसिद्धिः स्यात् भक्तियुक्तस्य पार्वती। श्री शनि राहु केतु हनुमत् बगलादेव्यार्पणमस्तु।